अधातो मदात्त्ययनिदानं नाम अध्यायं व्याख्यास्यामः इति ह आदयो महर्षयः तीक्ष्णोष्णरूक्षसूक्ष्म अम्लं आशुकरं लघु विकाशि विशदं मद्यम् ओजसोऽस्माद्विपर्ययः तीक्ष्णादयो विषेप्युक्ताः चित्तोपप्लाविनो गुणाः जीवितान्ताय जायन्ते विषे तूल्कर्षवृत्तितः तीक्ष्णादिभिर्गुणैर्मद्यं मन्दादीनोजसो गुणान् दशभिर्दशसङ्क्षोभ्य चेदो नयदि विक्रियाम् आद्ये मदे द्वितीये स प्रमादायदने स्थितः दुर्विकल्पहतो मूढः सुखमित्यभिमन्यते मध्यमुत्तमयोः सन्धिं प्राप्य राजसतामसः निरङ्कुश इव व्यालो न किञ्चिन्नाचरे जडः इयं भूमिरवद्यानां दौशील्यस्येदमास्पदम् एकोऽयं बहुमार्गायाः दुर्गदेर्देशिकः परम् निश्चेष्टशववच्छेदे तृतीये तु मदे स्थितः मरणादपि पापात्मा गतः पापतरां दशाम् धर्माधर्मं सुखं दुःखम् अर्थानर्थं हिताहितं यदासक्तो न जानाति कथं तच्छीलयेद् बुधः मध्ये मोहो भयं शोकः क्रोधो मृत्युश्च संश्रिताः सोन्मादमदमूर्च्छायाः सापस्मारापतानकाः यत्रैक स्मृतिविभ्रंशः तत्र सर्वम् असाधूयद् अयुक्तियुक्तमन्नं हि व्याधये मरणाय वा मद्यं त्रिवर्गधीधैर्यलज्जादे नाशनम् कृताहारा महाशनाः स्निग्धा सत्त्ववयोयुक्ता मद्यनित्यास्तदन्वया मेद कभाधिकाः मन्दवादपित्ता दृढाग्नयः विपर्ययेदिमाद्यन्ति विस्रब्धाः कुपिताश्च ये मद्येन चाम्लरूक्षेण साजीर्णे बहुनादि च पित्ताल् कभाल् सर्वैः चत्वारः स्युर्मदात्ययाः सर्वेऽपि सर्वैर्जायन्ते व्यपदेशस्तु भूयसा सामान्यं लक्षणं तेषां प्रमोहो हृदयव्यथा विड्भेदप्रदतं तृष्णा सौम्याग्नेयो ज्वरो रुचिः शिरपार्श्वस्थिरुक्कम्बो मर्मभेदस्तृगग्रहः उरोविबन्धस्तिमिरं कास श्वासप्रजागरः स्वेदोदिमात्रं विष्टम्भयधु चित्तविभ्रमः प्रलापच्छर्दिरुत्क्लेशो भ्रमो दुःस्वप्नदर्शनं विशेषाद् जागरश्वास कम्बमूर्धरुजोनिलाल् स्वप्ने भ्रमत्युत्पतति प्रेतैश्च सः भाषते पित्ताद् दाहज्वरस्वेद मोहादीसारतृड्भ्रमाः देहो हरिदहारिद्रो रक्तनेत्रकपोलता श्लेष्मणा छर्दिहृल्लास निद्रोदर्दाङ्गगौरवं सर्वजे सर्वलिङ्गत्वं मुक्त्वामद्यं पिबेत् य सहसानुजितं च अन्यद् तस्य ध्वंसकविक्षयौ भवेदां कष्टौ दुर्बलस्य विशेषतः ध्वंसके श्लेष्मनिष्ठीवः कण्ठशोषोऽधिनिद्रता शब्दासहत्वं तन्द्रा च विक्षयेऽङ्गशिरोदिरुक् हृत्कण्ठरोधसमोहश्वासस्तृष्णावमिर्ज्वरः निवृत्तो यस्तु मद्येभ्यो जितात्मा बुद्धिपूर्वकं विकारै स्पृश्यदे जातु न स शारीरमानसैः रजोमोहाहिदाहारपरस्य स्युस्त्रयो गदाः रसासृच्छेदनावाहिस्रोदोरोधसमुद्भवाः मदमूर्च्छायसंन्यासा यथोत्तरबलोत्तराः मदोत्र दोषैः सर्वैश्च रक्तमद्यविषैरपि सक्तानल्पद्रुदाभाष चलत्स्खलितचेष्टितः वादोद्भवे भवेद् पित्तेन क्रोधनो रक्तपीताभकलहप्रियः स्वल्पासम्बद्धवाक्पाण्डुः कभाध्यानपरो परोलसः। सर्वात्मा सन्निपातेन रक्ताद् स्तब्धाङ्गदृष्टिता पित्तलिङ्गं च मध्येन स्वराङ्गता विषे कम्बोधिनिद्रा च सर्वेभ्योऽभ्यधिगस्तु सः लक्षयेल्लक्षणोत्कर्षाद् वादादीन् शोणितादिषु अरुणं कृष्णनीलं वा घं पश्यन् प्रविशेत्तमः शीघ्रं च हृत्पीडा वेपधुर्भ्रमः कार्श्यं श्यावारुणा छाया मूर्च्छाये मारुदात्मगे पित्तेन रक्तं पीदं वा नभ पश्यन् विषेत्तमः विबुध्येद च सस्वेदो दाहतृक्तापपीडितः भिन्नविण्नीलपीताभो रक्तपीतागुलेक्षणः कभेन मेघसङ्काशं पश्यन्नाकाशमाविशेद् तमश्चिराच्च बुद्धेद सहृल्लासप्रसेगवान् गुरुभिः स्तिमिदैरङ्गैः आर्द्रचर्मावनद्धवत् सर्वाकृतिः त्रिभिर्दोषैः अपस्मार इवापरह पादयत्याशु निश्चेष्टं विना बीभल्सचेष्टितैः दोषेषु मदमूर्च्छायाः कृतवेगेषु देहिनां सन्यासो सन्न्यासो नौषधैर्विना वाग्देहमनसां चेष्टां मलाः संन्यासं सन्निपतिताः प्राणायतनसंश्रिताः कुर्वन्ति तेन पुरुष काष्ठभूतो मृदोपमः म्रियेतशीघ्रं शीघ्रं चेत् चिकित्सा न प्रयुज्यते अगाधे ग्राहबहुले सलिलौघ इवातटे सन्यासे വിമജ്ജന്തം നരമാശു നിവർത്ത മതമാന റോഷതോഷപ്രഭൃതിരരിജൈ പരിഷവംഗുക്തുക്ത സമം യുക്തിവിയുക്ത മദ്യേന ബലകാലദേശസാത്മ്യ പ്രകൃതിസഹായമയവസി പ്രവിഭജ്യ തദനുപം യു പതി तद् पिबत्यमृतम् इति निदानस्थाने निदानो नाम षष्ठोऽध्यायः